ॐ श्रीपरमात्मने नमः अथ सप्तमोऽध्यायः श्रीभगवानुवाच मया सप्तमनाः पार्थयोगं युञ्जन्मदाश्रयः असंशयम् समग्रम् माम् यथा ज्ञास्यसि तच्छृणु ज्ञानम् तेऽहंसविज्ञानम् इदम् वक्ष्याम्यशेषतः यज्ञात्वानेह ज्ञातव्यमवशिष्यते मनुष्याणाम् सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां वेत्तितत्वतः भूमिरापो नलो वायुःखं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरिष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे पराम् जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनी भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे ऋषु पुण्यो गन्धः च तेजश्चास्मि विभावसौ जीवनम् सर्वभूतेषु तपश्चास्मि तपस्विषु बीजम् माम् सर्वभूतानाम् विद्धिः पार्थसनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलम् बलवताम् चाहम् कामरागविवर्जितम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवीहेषा गुणमयि मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामे ताम् तरन्ति ते नमाम् दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः मायया परुतज्ञाना आसुरम् भावमाश्रिताः चतुर्विधा भजन्ते माम् जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थिज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः उदारा सर्व एवैते ज्ञानीत्वात्मैव मे मतम् आस्थितः स हि उक्तात्मा मामेवानुत्तमा गतिम् बहूनाम् जन्मनामन्ते ज्ञानवात्माम् प्रपद्यते सुदेवः सर्वमिति स महात्मासु दुर्लभः कामैस्तैस्तैरुतज्ञाना प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्थाय प्रकृत्या यो यो यां याम् तनुम् भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलाम् तस्या श्रद्धाम् तामेव विदधाम्यहम् स तया श्रद्धया लभते च ततः विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान्देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तम् व्यक्तिमापन्नम् मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमायासमावृतः ोऽयम् नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च चा भूतानि माम् तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपेषाम् त्वन्तगतम् पापं, जनानाम् पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ता भजन्ते माम् दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मम् कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः